भगवती आर्यतारादेव्या नमस्कारैकविंशतिस्तोत्रम्। नमस्तारे तुरवीरे तुत्तारे भयनाशिनी तुरे सर्वार्धदेतारे स्वाहाकारे नमोऽस्तु ते। नमस्तारे तुरवीरे क्षणद्युतिनिभेक्षणे त्रैलोक्यनाथवक्त्राब्ज विकसत्केसरोद्भवे नमः शतशरच्चन्द्र सम्पूर्णपटलानने तारासहस्रनिकर प्रहसत्किरणोज्ज्वले नमः कनकनीलाब्ज पाणिपद्मविभूषिते दानवीर्यतपश्शान्ति तितिक्षाध्यानगोचरे नमस्तथागतोष्णीश विजयानन्तचारिणी अशेषपारमिताप्राप्त जिनपुत्रनिषेविते नमस्तुत्तारहुंकार पूरिताशादिगन्तरे सप्तलोकक्रमाक्रान्त निःशेषाकर्षणक्षमे नमः शक्रानलब्रह्म मरुद्विश्वेश्वरार्चिते भूतवेतालगन्धर्व गणयक्षपुरस्कृते नमस्त्रिडितिफट्कार परयन्त्रप्रमर्दिनी प्रत्यालीढपदन्यासे शिखिज्वालाकुलोज्ज्वले नमस्तुरे महाघोरे मारवीरविनाशिनी भ्रुकुटीकृतवक्त्राब्ज सर्वशत्रुनिषूदिनी नमस्त्रिरत्नमुद्राङ्क हृदयाङ्गुलिविभूषिते भूषिताशेषदिक्चक्र निकरस्वकराकुले नमः प्रमुदितोद्दीप्त मुकुटाक्षिप्तमालिनी हसत्प्रहसतुत्तारे मारलोकवशङ्करी नमः समस्तभूपाल पटलाकर्षणक्षमे चलदभ्रुकुटिहुङ्कार सर्वापदविमोचिनी नमः शिखण्डखण्डेन्दु मुकुटाभरणोज्ज्वले अमिताभजटाभार भास्वरकिरणध्रुवे नमः कल्पान्तहुतभुक् ज्वालामालान्तरस्थिते आलीढमुदिताबद्ध रिपुचक्रविनाशिनी नमः करतलाघात चरणाहतभूतले भ्रुकुटीकृतहुङ्कार सप्तपातालभेदिनी नमः शिवे शुभे शान्ते शान्तनिर्वाणगोचरे स्वाहा प्रणवसंयुक्ते महापातकनाशिनी नमः प्रमुदिताबद्ध रिपुगात्रप्रभेदिनी दशाक्षरपदन्यासे विद्याहुङ्कारदीपिते नमस्तुरे पादघात हुङ्काराकारबीजिते मेरुमन्धर्वविन्ध्यश्च भुवनत्रयचालिनी नमः सुरेशराकार हरिणाङ्ककरस्थिते तारद्विरुक्तफट्कार अशेषविषनाशिनी नमः सुरगणाध्यक्ष सुरकिन्नरसेविते आबद्धमुदिताभोगकरी दुःस्वप्ननाशिनी नमश्चन्द्रार्कसम्पूर्ण नयनद्युतिभास्वरे हरद्विरुक्ततुत्तारे विषमज्वरनाशिनी। नमस्त्रितत्त्वविन्यासे शिवशक्तिसमन्विते। ग्रहवेतालयक्षगण नाशिनि प्रवरेतुरे। इति श्री सम्यक्सम्बुद्धवैरोचनाभिभाषितं भगवती आर्यतारादेव्या नमस्कारैकविंशतिस्तोत्रं सम्पूर्णम्।